नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भासनाटकस्य एकादश भागस्य विषये आलोचनां करिष्यामः। एतस्य एकादश भागस्य नाम भवति पाञ्चरात्र नाटकं भाषः। तर्हि अयान्तु विषयारम्भं कुर्मः। पाञ्चरात्रम् एकं रूपकम् अथवा नाटकम् अथवा दृश्यकाव्यं भवति। पाञ्चरात्रनाटकं भासः एव अरचयत्। पाञ्चरात्रनाटके त्रयः अंकाः सन्ति। यज्ञावसाने पांडवेभ्यः द्रोणाचार्यः अर्धराज्यं याचयामास। द्रोणाचार्यः दुर्योधनम् अर्धराज्यं प्रदातुं प्रतिज्ञातवान्। दुर्योधनः अर्धराज्यं पांडवेभ्यः दातुं प्रतिज्ञाम् अकरोत्। पाञ्चरात्रनाटकं महाभारतात् आगतम् अस्ति। पाञ्चरात्रनाटके नायकः युधिष्ठिरः भवति। पाञ्चरात्रनाटके खलनायकः दुर्योधनः अस्ति। पाञ्चरात्रनाटके द्रोणाचार्यः यजमानः अभवत्। पाञ्चरात्रनाटके द्रौपदी नायिका आसीत्। पाञ्चरात्रनाटके वीररसः प्रधानरसः भवति। पाञ्चरात्रनाटके गौडीरीतिः विद्यते। पाञ्चरात्रनाटके सात्वत्यारभटी वृत्ति विद्येते। पाञ्चरात्रनाटके ओजो गुणः प्रधानगुणः विद्यते। पाञ्चरात्रनाटके दुर्योधनस्य अर्धराज्य प्रदान विषयाः मुख्यत्वेन प्रतिपादिताः अस्ति। अद्य एतावत् पर्यन्तम् एकादश भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः द्वादश भागस्य विषये वयम् आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।